हरि ओम गंगे च मने चैव गोदावरी सरस्वती नर्मदे सिन्धु गंगा प्रवास एतानि पुण्यतीर्थानि आरात्रिककालबन्धं विष्णुर्विष्णुः अद्य पुण्यानि मार्गशीर्षे दशम्यां च शुक्ले मङ्गलवासरे उत्तरभाद्रपदि चन्द्रमास्यर्के वृश्चिके तथा महाराष्ट्रेऽस्मिन् अकोलाबोरगामेति नगरे सचिन नाम्ना सुभक्तस्य प्राचीनगृहमन्तरा गोळन्त्रा गौतमावसि कैलासलोचनात्मक दुर्गा प्रसादमासाद्य कनकेश्वर कृपया करिष्येऽहमद्य करिष्येऽहमपि चारित्रिकम् कनकेशबुधेशयोः पितृमातृकुलोद्धार हेतवे चास्ति मे मतिः जगन्नाथ परं पूज्य हरिहरात्मक गुरुः श्यामसुन्दर विश्वम्भरंसजाश्च मे सुपितरः जय दाशरथी नारायणीशानादयश्च मे श्रीकर वैद्यगोपी श्री वासुदेवः पितृपिता नृसिंहो रामभीमिश्च कैलासधर्मतो पिता श्रीकृष्णविघ्नपितृभ्यां सर्वे वैकुण्ठवासिनः भरद्वाजीयगोत्रेण राधा वैदेयति प्रिया वनमालेश्च मुक्ताय वैद्य सुवर्ण्यति प्रिया श्रीगणेशमति पुत्र भरत कृष्ण भीमदा मधुसूदन पुत्रेण त्रिलोचन सुपण्डित सुना पद्मावती कुन्तु सा वासन्ती च चञ्चला जगन्नाथ हृषीकेशो रजनीकान्तमातुला सर्वेषामस्तु वैकुण्ठे चिरवासश्च सर्वथा अपत्यानां च तेषामस्तु श्रीवृद्धि दिने दिने श्रीकृष्णाङ्कित हेमन्त हिमत मारुति प्रिया राममीरांसजा सर्वे मोहन विजयात्मकाः धीरज भाग्यसहेना अनुराधया प्रवीणता चारुणा जयया प्रीत्या स्तु सर्वथा सुजन्मनि सन्तोष सञ्जयात्मा श्री सौभाग्यवर्धकं चिरं स्वराज ओंकार शब्देन सद्यतां ध्वनिरमृता मनीषेशो विजयसि सार्थकसम्पदार्जकः सचिनान्नाशूलदेवश्री कान्तानीतात्मकः भाग्यश्रीकान्तराजश्री छायाकिशोरसन्ततिः विद्यागणेशधारी चास्तु समृद्धिसुवर्धकः सर्वे समस्तु कल्याण नामान्युच्चारणेन च सौभाग्यशालिनो सन्तु सर्वसौख्यार्जकाः चिरं। हरि ओं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राय जगन्नाथाय ते नमो नमः। नमस्ते महामाये त्रिपीठे सुरपूज्यते शङ्खचक्रहस्ते महालक्ष्मी नमस्ते। ॐ ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्ते नमो नमः। या देवी सर्वभूतेषु दुर्गारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ। वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव त्वमेव माता पिता त्वमेव त्वमेव बन्धुः त्वमेव त्वमेव विद्यासुगुं त्वमेव त्वमेव सर्वं मम देवदेव सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् अर्पणमस्तु यत् मया कृतं तदर्पणं श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम त्र्यंबकं जगामि सुगन्धिं विष्णुवर्धनं रमारोकमिमृतमुखमामृतमनोदपदीश्वराय नमो नमः। ओम नमो नमोदपदीश्वराय नमो नमः। ओम नमो नमोदपदीश्वराय नमो नमः। ओम उग्रब्रह्माणर्वातामकं नृसिंहं शरणवनमाम्यहम्। ओम सप्तमिखलक्ष्मीसिंहाभ्यं नमो नमः। ओम सप्तमिखलक्ष्मीसिंहाभ्यं नमो नमः। ओम सप्तमिखलक्ष्मीसिंहाभ्यं नमो नमः। ओम सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे अत्रागत्य पूजनकाले उपस्थित्य सर्वेषाम् उपरि तथा सौभाग्य वर्धनस्य फलं प्राप्स्यते तथैव वरं देहि। ओम सर्वेभ्यो देवेभ्यो नमो नमः। ओम सर्वेभ्यो देवेभ्यो नमो नमः। ओम विश्वगर्भाय नमो नमः। ओम विश्वगर्भाय नमो नमः। ओम विश्वगर्भाय नमो नमः। सर्वेषां उदनं पूर्ति भवतु, कोऽपि दुःखी न भवतु। सर्वेषां उदरपूर्तिर्भवतु। क्षुधा तृषाभ्यं कोऽपि तृषितः क्षुधार्तः न भवतु। सर्वेषां मङ्गलं भवतु। सर्वे सुखेन तिष्ठन्तु। विश्वकल्याणाय यथा सम्भवः मया कृतकर्मणा फलं प्राप्यताम् इति मे मतिः। ओम श्रीलक्ष्मीसिंहाभ्यं नमो नमः। यत् मया कृतं श्रीलक्ष्मीसिंहार्पणमस्तु नमः। श्रीगुरुचरणाभ्यं नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमो नमः। ओम श्रीकृष्ण गोविन्दाय नमो नमः। ओम श्रीकृष्ण गोविन्दाय गोपीजनवल्लभाय नमो।